ॐ प्रण इन्दो महेतन ऊर्मिन्न बिभ्रदर्शसि अभिदेवाङ्कजास्याः मते दुष्टाधिजाहितः सोमा हिन्वे परावति विप्रस्य धारया कविः अयम् देवेषु जागृविः सुत एति पवित्र आ सोमा जाति विचर्षणिः स नः पवस्व वाजयश्चक्राणश्चारुमध्वरम् बर्हिष्माम् आविवासति स नो भगा आजवाजवे विप्रवीरः सदा वृधः सोमा देवेष्वाजमद स नो अद्य वसुत्तये क्रतुविद्गातुमित्तमः वाजञ्जय शिश्रवो बृहत् सपवस्वमदाय देववीतये इन्दविन्द्राय पीतये स नो अर्षाभिदूत्या अन्त्वमिन्द्राय तोषसे देवान् सखिभ्य आवरम् उत त्वामरुणम् वयम् गोभिरञ्ज्मो मदायकम् विनो राजे दुरो वृधे अत्यो पवित्रमक्रमेद्वाजेधुरन्नयामनि इन्दुर्देवेषु पत्यते स मे सखायो अस्वरन्वने क्रीळन्दमत्यविम् इन्दुर्नावा अनोषत तया पवस्वधारजा पीतो विचक्षसे इन्दो स्तोत्रे सुवीर्यम् असृग्रम् देववेतयेत्या सहकृत्या इव क्षरन्तः पर्वतावृधाः परिष्कृता स इन्दवो जोषेव पित्र्यावति वायुम् सोमा असृक्षत एते सोमा स इन्दवः प्रयस्वन्तश्चमोसुतोः इन्द्रम् वर्धन्ति कर्मभिः आधावदा सुहस्त्यः शुक्रा गृह्णीत मन्थिना गोभिः श्रेणीत मत्सरम् स पवस्वधनञ्जय प्रयन्ता राधसो महः अस्मभ्यम् सोमगातुमित एतम् मृजन्ति मर्ज्यम् पवमानन्दशक्षिपाः इन्द्राजमत्सरम् मदम् अजा सोमः सुकृत्यजा महश्चिदभ्यवर्धत मन्दान उद्वृषायते कृतानेदस्य कर्त्वा चेतन्ते तस्युतर्हणा ऋणा च धृष्टश्च यते आत्सोम इन्द्रियो रसो वज्रः सहस्रसा भवत् उक्थं यदस्य जायते स्वयं कविरविधर्तरि विप्राजरत्नमिच्छति यदि एमरमृज्यते धियाः सिषासतो रजीणां वाजेश्वरवतामिव भरे एषु जिज्ञुषामसि तन्त्वा नम्नानि बिभ्रतं सधस्थे एषु महोदिवः चारुं सुकृत्यजेमहे संरक्तधृष्टमुख्यम् महामहिव्रतं मदम् शतं पुरोरुरुक्षणिम् अतस्त्वा रजिमभिराजानं सुक्रतो दिवः सुपर्णो औ व्यधिर्भरद विश्वस्मा इत्स्वर्दृशे साधारणं रजस्तुरम् गोपामृतस्य बिर्भरद अधा हिन्वान इन्द्रियञ्ज्यायो महित्वमानशे अभिष्टिकृद्विचर्षणिः पवस्व वृष्टिमासु नोपामोर्मिन् दिवस्परि अयक्ष्मा बृहतीर्षाः तजा पवस्वधारजायजागाव इहागमन् जन्यास उपनो गृहम् घृतम् पवस्वधारजा यज्ञेषु देववीतमः अस्मभ्यम् वृष्टिमापव स न ऊर्जेव्या अव्ययम् पवित्रम् धावधारजा देवासः शृणवन्हिकम् पवमानो अशिष्यदद्रक्षांस्य पजङ्घनत रत्नवद्रोचयन् ऋचाः उत्ते शुष्मास ईरते सिन्धोरोर्मेरिवस्वनः बाणस्य चोदया पविम् प्रसवेत उदीरते तिस्रो वाचो मखस्युवाः यदव्य एषि सानवि अव्यो वारे परिप्रियम् हरिम् हिन्वञ्जद्रिभिः पवमानम् मधुश्च्युतम् आपवस्वमदिन्दमपवित्रम् धारया कवे अर्कस्य योनिमासदम् स पवस्वमदिन्दमगोभिरञ्जानो अक्तुभिः इन्दविन्द्राय पीतये। अध्वर्यो अद्रिभिः सुतम् सोमम् पवित्र आसृज। पुनीहीन्द्राय पातवे। दिवः पेयोषमुत्तमम् सोममिन्द्राय वज्रिणे। सुनाता मधुमत्तमम्। तवत्य इन्दो अन्धसो देवा मधोर्व्यश्नते। पवमानस्य मरुताः। त्वम् हि सोमवर्धयन् सुतो मदाय भोर्णजे। वृषन् स्तोतारमोदये। अभ्यर्षविचक्षणपवित्रम् धारया सुतः। अभिवाजमुतश्रवाः। परिद्यक्षः सनद्रजर्भरद्वाजम् नो अन्धसा। सुबानो अर्ष पवित्र आ। तव प्रत्नेभिरध्वभिरव्यो वारे परिप्रियः। सहस्रधारो जात्तना। चरुर्नजस्तमीङ्खजेन्दो न दानमीङ्खय। वधैर्वधस्तमीङ्खय। निशुष्ममिन्दवेषाम् पुरुहोतजनानाम्। यो अस्मान् आदिदेशति। शतन्न इन्द ऊतिभिः सहस्रम् वाशुचीनाम्। पवस्वमम् हयद्रजिः। उत्ते शुष्मासो अस्थो रक्षो भिन्दन्तो अद्रिवः। नुदस्वजाः परिस्पृधाः। अयानि जघ्निरोजसारथसङ्गे धने हिते। स्तवा अबिभृशा हृदा। अस्यौ व्रतानि नाधृषे पवमानस्य दोढ्या। रुजयस्त्वा प्रतन्यते। तम् हिन्वन्द्यमदच्युतम् हरिम् नदेषु वाजिनम्। इन्दमिन्द्राजमत्सरम्। अस्य प्रत्नामनद्युतम् शुक्रम् दुदुह्रे अह्रजः। पजः सहस्रसामृषिम्। अयम् सूर्य इवोपदृगयम् सरांसि धावते। सप्त प्रपद आदिवम्। अयम् विश्वानि तिष्ठति पुनानो भुवनोपरि। सोमा देवो न सूर्याः। परिणा देववीतये वाजाम् अर्षसि गोमतः। पुनान इन्दविन्द्रयोः। यवै यवन्नो अन्धसा पुष्टम् पुष्टम् परिस्रव। सोमविश्वा च सौभगा। इन्दो यथा तपस्तपो यथा ते जातमन्धसः। निबर्हिषि प्रिये सदः। उत नो गोविदश्ववित्पवस्व सोमान्धसा। मक्षोदमेभिरहभिः। यो जिनाति न जीयते हन्ति शत्रुमभीत्य। सपवस्व सहस्रजित। परिसोमरतम् बृहदाशुः पवित्रे अर्षति। विघ्नम् रक्षांसि देवयोः। यत्सोमो वाजमर्षति शतन्धारा अपस्युवाः। इन्द्रस्य सख्यमा विशन्। अभित्वायोषणो दशजारन्न कन्या आनोषत। मृज्यसे सोमसातजे। त्वमिन्द्राय विष्णवे स्वादुरिन्दो परिस्रव। नृन् स्तोतॄन् पाह्यंहसः। प्रदेधारा असश्चतो दिवो नयन्ति पृष्ठजाः। अच्छावाजम् सहस्रिणम्। अभिप्रियाणि काव्या विश्वाचक्षाणो अर्षति। हरिस्तुञ्जान आयुधा। समर्मृजान आयुभिरिभो राजेव सौरतः। श्येनो न वंसुषीदति। स नो विश्वा दिवो वसोतो पृथिव्या अधि। पुनान इन्दवाभर। तरत्समन्दीधावति धारा सुदस्यान्धसः। तरत्समन्दीधावति। उस्रावेदवसो नाम् वर्तस्य देव्यवसः। तरत्समन्दीधावति। ध्वस्रयोः पुरुषम् जोरा सहस्राणि दद्महे। तरत्समन्दीधावति। आयजो अस्त्रिंशदन्तना सहस्राणि च दद्महे। तरत्समन्दीधावति। पवस्व गोजिदश्वजिद्विश्वजित्सोमरण्यजित। प्रजापत्रत्नमाभर। पवस्वाद्भ्यो अदाभ्यः पवस्वौषधीभ्यः। पवस्वधिषणाभ्यः। त्वं सोमपवमानो विश्वानि दुरितातर। कविः सेदनि बर्हिषि। पवमानस्वर्विदो जायमानो भवो महान्। इन्दो विश्वाम् अभीदसि। प्रगायत्रेण गायदपवमानम् विचर्षणिम्। इन्दम् सहस्रचक्षसम्। त्वन्त्वा सहस्रचक्षसमथो सहस्रभर्णसम्। अतिवारमपाविशः। अतिवारान् पवमानो अशिष्यदत्कलशाम् अभिधावति। इन्द्रस्य हार्द्या आविशन्। इन्द्रस्य सोमराधशेषम् पवस्व विचर्षणे। प्रजापत्रेत आभर। अजापीते परिस्रवयस्त इन्दो मदेष्वा। अवाहन्नवतेर्नव। पुरः सद्य इत्थाधिजे दिवो दासाय शम्बरम्। अधत्यन्तर्वशंयतुम्। परिणो अश्वमश्वमिद्गोमदिन्दो हिरण्यवत्। क्षरा सहस्रणीरिषाः। पवमानस्य ते वयम् पवित्रमभ्यन्दतः। सखित्वमावृणीमहे। ये ते पवित्रमोर्मयो भिक्षरम् दिधारय। तेभिर्नः सोममृळय। स नः पुनान आभररजिम् वीरवदेविषम्। ईशानः सोमविश्वताः। एतमुत्यन्दशक्षिपो मृजन्ति सिन्धुमातरम्। समादित्येभिरक्षत। समिन्द्रेणोतवाजुना सुद एति पवित्र आ। संसौर्यस्य रश्मिभिः। स नो भगाय वायवे पोष्णे पवस्व मधुमान्। चारुर्मित्रे वरुणे च। उच्चाते जातमन्धसो दिविषद्भौम्यादते। उग्रम् शर्म महिश्रवाः। एना विश्वान्यर्य आद्युम्नानि मानुषाणाम्। सिषा सन्तो वनामहे। स न इन्द्राय जज्जवे वरुणाय मरुभ्याः। वरिवो वित्परिस्रव। उपोषु जातमप्तुरङ्गोभिर्भङ्गम् परिष्कृतम्। इन्दम् देवा अजासिषः। तमिद्वर्धन्तु नो गिरो वत्सम् संशिश्वरीरिव। य इन्द्रस्य हृदं सनेः। अर्षाणः सोमशङ्गवे धक्षस्व विप्यषेमिषम्। वर्धा समुद्रमुख्यम्। पवमानो अजीजनद्दिवश्चित्रम् नदञ्जतम्। ज्योतिर्वैश्वानरम् बृहद्। पवमानस्य तेन सोमदो राजन्नदुच्छुनः। विवारमव्यमर्षति। पवमानरसस्तव दक्षो विराजति द्युमान्। ज्योतिर्विश्वम् स्वर्दृशे। यस्ते मदो वरेण्यस्तेनापवस्वान्धसा। देवावीरघशंसः। दग्धिर्वृत्रममित्रयम् सस्तिरवाजम् दिवे दिवे। गोषा ओ अश्वसा असि। सम्मिश्लो अरुषो भवसोपस्थाभिर्नधेनुभिः। सीदञ्छेनो न यो निमा। सपवस्वज आविधेन्द्रम् वृत्राय हन्तवे। वव्रिवांसम् महीरवः। सुवीरा सोपयन्धना जयेम सोममेढ्वः। पुनानो वर्धनो गिराः। त्वोता सस्तवावसास्याम वन्वन्त आमुराः। सोमौ व्रतेषु जागृहि। अपघ्नन् भवते मृधापसोमो अरावणः। गच्छन्निन्द्रस्य निष्कृतम्। महो नो राज आभरपवमान जहि मृधाः। रास्वेन्दो वीरवद्यशाः। नत्वा शतम् जनः कृतो राधो दित्सन्तमामिनन्। यत्पुनानो मखस्य से। पवस्वेन्दो वृषा सुतः कृधीनो यशसो जने। विश्वा अपद्विषो जहि। अस्य ते सख्ये भजन्तवेन्दोद्यम् न उत्तमे। सासह्यामवृतन्यतः। या ते भीमान्यायुधा दिग्मानि सन्ति धोर्वणे। रक्षा समस्य नो निदः। एते असृग्रमिन्दवस्थिरः पवित्रमाशवाः। विश्वा अन्यभिसौभगा। विघ्नन्तो दुरिता पुरुसुगातो गाजवाजिनाः। तना कृण्वन्तो अरवते। कृण्वन्तो परिवोगवेभ्यर्षन्ति सुष्ठुतिम्। इळावस्मभ्यम् संयतम्। असाव्यम् शुर्मदा अजाप्सुदक्षो गिरिष्ठाः। श्येनो न योनिमासदत। शुभ्रबन्धो देववातमप्सुधोतो नृभिः श्रुतः। स्वदन्ति गावः पयोभिः। आदेमश्वन्न हेतारोषो शुभन्नमृताय। मध्वरसं सधमादे। यास्ते धारा मधुश्च्युता सृग्रमिन्द ऊतये। ताभिः पवित्रमासदः। सो अर्षेन्द्राजपीतये तिरो रोमाण्यव्यया सेदन्यो नावनेष्वा त्वमिन्दो परिस्रवस्वादिष्ठो अङ्गिरोभ्यः वरिवो विद्घृतम् वयाः। अयम् विचर्षणरहितः पवमानः स चेदते हिन्वान आप्यम् बृहद। एष वृषा वृषौ व्रतः पवमानो अशस्तिः करद्वसो निदाशुषे। आपवस्व सहस्रणम् रयिङ्गोमन्दमश्विनम् पुरश्चन्द्रम् पुरस्पृहम्। एषस्य परिषिच्यते परमृज्यमान आयुभिः उरुगायः कविक्रतुः सहस्राजशतामघो विमानो रजसः कविः इन्द्राजपवते मदाः। गिरा जात इह स्तुत इन्दुरिन्द्राजधीयते विर्यानावसता विव पवमानः स्वतो नृभिः स्वभाजमिवासरद समोषशक्मनासदम्। तन्त्रिपृष्ठे त्रिबन्धुरे रथे युञ्जन्ति जातवे ऋषीणाम् सप्तधेतिभिः। तं सोतारोधनस्प्रदमाशम् वाजा जजातवे हरिम् हिनातवाजिनम्। आविशन् कलशम् सदा विश्वा अरशन्नभिश्रियाः शूरो न घोषतिष्ठति। आद इन्दोमदाजकम्पजो दुहन्त्याजवाः देवा देवेभ्यो मधो आनः सोमम् पवित्र आसृजता मधुमत्तमम् देवेभ्यो देवश्रुत्तमम्। एते सोमा असृक्षतगृणानाः श्रवसे महे मदिन्दमस्य धारज अभिगव्यानि वीतये नृम्णा पुनानो अर्षसि सनद्वाजः परिस्रव उदनो गोमतेरुषो विश्वा अर्षवरिष्टुभाः गृणानो जमदग्निना पवस्व वाचो अग्रियः सोमचित्राभिरोधिभिः अभिविश्वानि काव्या त्वं समुद्रिया अपो अग्रियो वाच ईरयन् पवस्व विश्वमेजया। त्वभ्येमा भुवना कवे महिम्ने सोमदस्थिरे तुभ्यमर्षन्ति सिन्धवः प्रते दिवो न पृष्ठजोधाराजन्त्यसश्चताः अभिशुक्रामुपस्थिरम्। इन्द्राजेन्दुम् पुनेतनोग्रम् दक्षाजसाधनम् ईशानम् वेतिराधसम् पवमानरतः कविः सोमः पवित्रमासदत दधत्स्तोत्रे सुवीर्यम्। आपवस्व सहस्रिणम् रयिम् सोम सुवीर्यम् अस्मे श्रवांसि धारय इषमोर्जम् च पिन्वस इन्द्राजमत्सरिन्दमः चमोऽश्वानिषेदसे सुद इन्द्राजविष्टवे सोमः कलशे अक्षरत मधुमाम् अस्तु वायवे। एते असृक्रमाशवो जह्वरांसि बभ्रवाः सोमा ऋतस्य धारया इन्द्रम् वर्धन्तो अप्तरः कृण्वन्तो विश्वमार्यम् अपघ्नन्तो अरावणः सुता अनुस्वमारजोऽभ्यर्षन्ति बभ्रवाः इन्द्रम् गच्छन्त इन्दवः अजापवस्वधारजायजासौर्यमरोचजः हिन्वानो मानुषेरपः अयुक्तसोर एदशम् पवमानो वनावधे अन्तरिक्षेण जातवे उदत्या हरितो दशसोरो अयुक्तजातवे इन्दरिन्द्र इति ब्रुवन् परेतो वाजवे सुतम् गिर इन्द्राजमत्सरम् अव्योवारेषु सिञ्चत पवमानविदारयमस्मभ्यम् सोमदुष्टरम् यो दोडाशो मनुष्यत अभ्यर्षसहस्रिणम् रयिङ्गोमन्दमश्विनम् अभिवाजमुदश्रवाः सोमा देवो न सौर्योद्रिभिः पवते सुतः दधानः कलशे रसम्। एते धामान्यार्या शुक्रारदस्य धारया वाजङ्गोमन्दमक्षरन् सुता इन्द्राजवज्रणे सोमा सोदध्याशिरः पवित्रमत्यक्षरन् प्रसो ममधुमत्तमो राजे अर्ष पवित्र आ मदोजो देववीतमः तमे मृजन्त्याजवो हरिन्नदेषु वाजिनम् इन्दमिन्द्राजमत्सरम्। आपवस्व हिरण्यवदश्वावत्सोमवीरवत् वाजङ्गोमन्तमाभर परिवाजेन वाजयुमभ्यो वारेषु सिञ्चत इन्द्राजमधुमत्तमम् कविम् व्रजन्तिमर्ज्यम् धेभिरविप्रा अवस्यवाः वृषाकनिक्रदर्शते वृषणम् देभिरप्तरम् सोममृतस्य धारया मते विप्राः समस्वरन् पवस्वदेवाजुषगिन्द्रम् गच्छतु ते मदाः वाजुमारोह धर्मणा पवमाननितोषसे रजम् सामश्रवाय्यम् प्रजः समुद्रमाविश अपघ्नन् पवसे मृधः क्रतुवित्सोममत्सरः नुदस्वादेव युञ्जनम् पवमाना असृक्षत सोमाः शुक्रास इन्दवः अभिविश्वानि काव्या पवमानास आशवः शुभ्रा असृग्रमिन्दवः घ्नन्तो विश्वा अपद्विषाः पवमाना दिवस्पर्यन्तरिक्षादसृक्षत पृथिव्या अधिसानवि पुनानः सोमधारयेन्दो विश्वा अपसृधाः जहि रक्षांसि सुक्रतो अपघ्नन् सोमरक्षसोऽभ्यरशकनिक्रदत द्युमन्तम् शुष्ममत्तमम् अस्मे वसो निधारय सोमदिव्यानि पार्थिवा इन्दो विश्वा निवार्या वृषा सोमद्यमाङ्कसि वृषा देववृषौ रतः वृषा धर्माणि दधिषे वृष्णस्ते वृष्ट्यं शवो वृषावनं वृषामदाः सत्यं वृषन् वृषेदसि अश्वो न चक्रतो वृषा सङ्गा इन्दो समरवतः विना राजे दुरो वृधि असृक्षतप्रवाजिना गव्या सोमासो अश्वजा शुक्रासो वीरजाशवाः शुम्भमानारदाजभर्मृज्यमानागभस्योः पवन्ते वारे अव्यये ते विश्वा दाशुषे वसु सोमा दिव्यानि पार्थिवा पवन्तामान्तरिक्ष्या पवमानस्य विश्ववित्प्रदे सर्गा असृक्षत सूर्यस्येव न रश्मयाः केतुम् गृण्वन् दिवस्परि विश्वा आरोपाभ्यर्षसि समुद्रः सोमपिन्वसे हिन्वानो वाजमिष्यसि पवमानविधर्मणि अग्रान् देवो न सूर्याः इन्दः पविष्टचेतनः प्रियः कवीनाम् मति सृजदश्वम् रथेरिव ऊर्मिर्यस्ते पवित्र आदे भावेः पर्यक्षरत सीदन् ऋतस्य योनिमा स नो अर्ष पवित्र आमदो यो देववीतमः इन्दविन्द्राय पीतये इषे पवस्वधारजा मृज्यमानो मनीषिभिः इन्दो रुचाभिगा इः पुनानो परिवस्कृभ्योर्जञ्जनाय हरे सृजान आशिरम् पुराणो देववीतज इन्द्रस्य जाहि निष्कृतम् द्युतानो वाजिभिर्जतः प्रहिन्वानास इन्दवाच्छा समुद्रमाशवाः धिया ज्योता असृक्षत मरभृजानास आजपा वृथा समुद्रमिन्दवः अग्मन्मृतस्य योनिमा परिणोजाह्यस्पजुर्विश्वावसोऽन्योजसा पाहि नः शर्म वीरवत् मिमादिवह्निरेतशः पदं युजानरुक्मभिः रजत्समुद्र आहितः आयद्योनिं हिरण्ययमाशुररथस्य सीदते जहात्यप्रचेतसः अभिवेना अनोषते जक्षन्ति प्रचेतसः मज्जन्त्यभिचेतसः इन्द्राजेन्दमरुत्पदे पवस्व मधुमत्तमः ऋतस्य योनिमासदम् तन्वा विप्रावचोविदः परिष्कृण्वन्ति वेधसाः सन्वा मृजन्त्याजवाः रसन्ते मित्रो अर्जमा पिबन्ति वरुणः कवे पवमानस्य मरुताः त्वं सोमविपश्चितम् पुनानो वाचमिष्यसि इन्दो सहस्रभर्णसम् उत सहस्रभर्णसं वाचम् सोममखस्यवम्। पुनान इन्दवाभर पुनान इन्दवेषाम् पुरहोतजनानाम् प्रियः समुद्रमाविश दविद्युदत्यारुचापरिष्टाभन्द्या कृपा सोमा शुक्रागवाशिरः हिन्वानो हेतृभिर्यत आवाजम् वाज्यक्रमीत सीदन्तो मनुषो यथा ऋधक्सोमस्वस्तये सञ्जग्मानो दिवः कविः पवस्वसूर्यो दृशे। इति प्रथमोऽध्यायः।